नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। संबलपुरस्य पीरबाबा मार्गे विस्फोट घटना। संबलपुर पीरबाबा मार्गे विस्फोट अनन्तरं जिल्ला अधिकारी अक्षय सुनील अग्रवालस्य संबलपुर नगरेण सह जिल्लायां शान्तिं स्थापयितुं निवेदयति। छायाचित्रयन्त्रस्य आधारेण परितः स्थितेः च आधारेण आरक्षि वैज्ञानिकदलेन घटनायाः अन्वेषणं कुर्वन् आरोपी शीघ्रमेव गृहीता भविष्यति इति जिला दण्डाधिकारी अवदत्। बिजु जनता दलेन निर्वाचनप्रार्थीसूचेः घोषणा कृता। ह्यः बिजु जनता दलः प्रथमचरणस्य अभ्यर्थीसूचेः घोषणा कृतवान्। बिजु जनता दलेन विधानसभा लोकसभा अभ्यर्थिनां सूची घोषिता। बिजु जनता दलः जगन्नाथ सारकां विषमकटकतः, रघुनाथ गमांग गुणपुरतः, अनसूया माझी रायगढ़तः, देवेश आचार्य वरगढ़तः चयनं कृतवान्। भाजपा दलेन तारका प्रचारकानां सूची घोषिता। भाजपा दलः लोकसभा निर्वाचनार्थं त्रयाणां राज्यानां कृते तारका अभियानस्य सूचीं प्रकाशितवान्। प्रधानमंत्री नरेंद्र मोदी, गृहमंत्री अमित शाह, भाजपा राष्ट्रीय अध्यक्ष जेपी नड्डा, पथ परिवहन मंत्री नितिन गडकरी त्रिषु राज्येषु प्रचारं करिष्यन्ति। उत्तर प्रदेशे मुख्यमंत्री योगी आदित्यनाथः दलपक्षतः तारका प्रचारकरूपेण प्रचारं करिष्यति। रामचरणः स्वपरिवारेण सह तिरुपति मन्दिरं गतवान्। दक्षिणस्य गतिशीलः अभिनेता चिरञ्जीवी तस्य पुत्रः अभिनेता रामचरणः अस्ति। अद्य सः स्वस्य 29तमं जन्मदिनम् आचरति। जन्मदिनस्य अधिकं विशेषं कर्तुम् अभिनेता ईश्वरस्य दृष्ट्या स्वदिनस्य आरम्भं कृतवान्। पत्नी उपासना कामिनी तथा पुत्री क्लीनकार कोनिडेलया सह तिरुपति बालाजी मन्दिरस्य भ्रमणं कृतवान्। भारतस्य आन्तरिककार्येषु हस्तक्षेपं न कर्तव्यम्। दिल्ली मुख्यमंत्री अरविंद केजरीवालस्य गृहीतविषये टिप्पणी भारतेन अमेरिकादेशाय दृढप्रतिक्रिया दत्ता। भारतेन दृढतया उक्तं यत् भारतस्य आन्तरिककार्येषु हस्तक्षेपः सम्यक् नास्ति। एतेन सह अमेरिका दूतावासस्य मिशनस्य उपप्रमुखी ग्लोरिया बर्बिना इत्यनेन सह भारतीय विदेश मन्त्रालयस्य पक्षतः प्रतिक्रियां दातुं कथितम् अस्ति। सुरक्षारक्षकैः 6 नक्सलजनाः मारिताः। छत्तीसगढस्य बीजापुरे बुधवासरे प्रातःकाले सुरक्षाकर्मचारिभिः सह संघर्षे महिला कार्यकर्ता सहिता 6 नक्सलजनाः मारिताः। एतत् एकेन आरक्षि अधिकारिणा उक्तम् आसीत्। बस्ती रेंजर सुंदरराज पी आरक्षि महानिरीक्षकेण पीटीआई इत्येनं सूचना प्रदत्ता। उत्तापेन सह केषुचित् स्थानेषु किञ्चित् वर्षा अभवत्। बंगोपसागरे गुरुचापबलं प्रचलति। अस्मात् कारणात् जलबाष्पपूरितः वायुः राज्ये प्रविशति। ह्यः तापमानं 38 डिग्रीतः उपरि आसीत्। एकस्मिन् वा द्वयोः स्थाने 29 डिग्री स्पर्शम् अकरोत्। तथैव पुनः 28तः तापमानं वर्धिष्यति। 29 दिनाङ्कपर्यन्तं प्रचण्डः भविष्यति। केषुचित् स्थानेषु तापमानं 40 डिग्री पर्यन्तं भवितुं शक्नोति। पाकिस्तानेन अधिकृतः कश्मीरः भारतस्य अस्ति। केन्द्रीय गृहमन्त्री अमित शाहः अवदत् यत् पाकिस्तान अधिकृतः कश्मीरः भारतस्य भागः अस्ति। एतत् च वास्तविकता अस्ति। पीओके नगरस्य मुस्लिम भ्रातरः अपि अस्माकं सन्ति। भूमिः अपि अस्माकम् एव अस्ति। पाकिस्तानेन पीओके अवैधरूपेण गृहीतम् अस्ति इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।